जन्मकर्म च मे दिव्यं जन्मकर्म च मे दिव्यं जन्मकर्म च मे दिव्यम् एवं यो वेत्ति तत्वतः एवं यो वेत्ति तत्त्वतः एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म त्यक्त्वा देहं पुनर्जन्म त्यक्त्वा देहं पुनर्जन्म नैति मामेतिसोर्जुन नैति मामेतिसोर्जुन नैति मामेतिसोर्जुन जन्मकर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः जन्मकर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेतिसोर्जुन त्यक्त्वा देहं पुनर्जन्म नैति मामेतिसोऽर्जुन त्यक्त्वा देहं पुनर्जन्म नैति मामेतिसोऽर्जुन जन्मकर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेतिसोऽर्जुन जन्मकर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेतिसोऽर्जुन जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन